योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। आबाहु पुरुषाकारं शङ्खचक्रासिधारिणं सहस्रशिरसं श्वेतं प्रणमामि पतञ्जलिम्। ॐ परमात्मने नमः। श्रीपातञ्जलयोगदर्शनम् अथ साधनपादः। तपस्वाध्यायेश्वरप्रणिधानानि क्रियायोगः। तपस्वाध्यायेश्वरप्रणिधानानि क्रियायोगः। तपस्वाध्यायेश्वरप्रणिधानानि क्रियायोगः। समाधिभावनार्थः क्लेशतनुकरणार्थश्च। समाधिभावनार्थः क्लेशतनुकरणार्थश्च। समाधिभावनार्थः क्लेशतनुकरणार्थश्च। अविद्यास्मिता रागद्वेषाभिनिवेशाः क्लेशाः। अविद्यास्मिता रागद्वेषाभिनिवेशाः क्लेशाः। अविद्यास्मिता रागद्वेषाभिनिवेशाः क्लेशाः। अविद्याक्षेत्रमुत्तरेषां प्रसुप्ततनुविच्छिन्नोदाराणाम्। अविद्याक्षेत्रमुत्तरेषां प्रसुप्ततनुविच्छिन्नोदाराणाम्। अविद्याक्षेत्रमुत्तरेषां प्रसुप्ततनुविच्छिन्नोदाराणाम्। अनित्याशुचिदुःखानात्मसु नित्यशुचिसुखात्मख्यातिरविद्या। अनित्याशुचिदुःखानात्मसु नित्यशुचिसुखात्मख्यातिरविद्या। अनित्याशुचिदुःखानात्मसु नित्यशुचिसुखात्मख्यातिरविद्या। दृग्दर्शनशक्त्योरेकात्मतेवास्मिता। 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 सुखानुशयी रागः। सुखानुशयी रागः। सुखानुशयी रागः। दुःखानुशयी द्वेषः। दुःखानुशयी द्वेषः। दुःखानुशयी द्वेषः।
स्वरसवाही विदुषोऽपि तथारूढोऽभिनिवेशः स्वरसवाही विदुषोऽपि तथारूढोऽभिनिवेशः स्वरसवाही विदुषोऽपि तथारूढोऽभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ते प्रतिप्रसवहेयाः सूक्ष्माः ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यानहेयास्तद्वृत्तयः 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 क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः सतिमूले तद्विपाको जात्यायुर्भोगाः सतिमूले तद्विपाको जात्यायुर्भोगाः सतिमूले तद्विपाको जात्यायुर्भोगाः ते ह्लादपरितापफलाः पुण्यापुण्यहेतुत्वात् ते ह्लादपरितापफलाः पुण्यापुण्यहेतुत्वात् ते ह्लादपरितापफलाः पुण्यापुण्यहेतुत्वात् परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः हेयं दुःखमनागतम् हेयं दुःखमनागतम् हेयं दुःखमनागतम् द्रष्टृदृश्ययोः संयोगो हेयहेतुः द्रष्टृदृश्ययोः संयोगो हेयहेतुः द्रष्टृदृश्ययोः संयोगो हेयहेतुः प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं
गुणात्मकं भोगापवर्गार्थं दृश्यम् विशेषा विशेषलिङ्गमात्रा लिङ्गानि गुणपर्वाणि विशेषा विशेषलिङ्गमात्रा लिङ्गानि गुणपर्वाणि विशेषा विशेषलिङ्गमात्रा लिङ्गानि गुणपर्वाणि द्रष्टा दृशिमात्रः शुद्धोऽपि प्रत्ययानुपश्यः द्रष्टा दृशिमात्रः शुद्धोऽपि प्रत्ययानुपश्यः द्रष्टा दृशिमात्रः शुद्धोऽपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्यात्मा तदर्थ एव दृश्यस्यात्मा तदर्थ एव दृश्यस्यात्मा कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात् कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात् कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात् स्वस्वामिशक्त्यो स्वरूपोपलब्धिहेतुः संयोगः स्वस्वामिशक्त्यो स्वरूपोपलब्धिहेतुः संयोगः स्वस्वामिशक्त्यो स्वरूपोपलब्धिहेतुः संयोगः तस्य हेतुरविद्या तस्य हेतुरविद्या तस्य हेतुरविद्या तदभावात् संयोगाभावो हानन्तदृशेः कैवल्यम् तदभावात् संयोगाभावो हानन्तदृशेः कैवल्यम् तदभावात् संयोगाभावो हानन्तदृशेः कैवल्यम् विवेकख्यातिरविप्लवाहानोपायः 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 तस्य सप्तधा प्रान्तभूमिः प्रज्ञा तस्य सप्तधा प्रान्तभूमिः प्रज्ञा तस्य सप्तधा प्रान्तभूमिः प्रज्ञा योगाङ्गानुष्ठानादशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातेः योगाङ्गानुष्ठानादशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातेः योगाङ्गानुष्ठानादशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातेः
यमनियमासनप्राणायामप्रत्याहारधारणाध्यानसमाधयोष्टावङ्गानि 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 अहिंसा सत्यास्तेयब्रह्मचर्या परिग्रहा यमाः अहिंसा सत्यास्तेयब्रह्मचर्या परिग्रहा यमाः अहिंसा सत्यास्तेयब्रह्मचर्या परिग्रहा यमाः जातिदेशकालसमयानवच्छिन्नाः सार्वभौमा महाव्रतम् जातिदेशकालसमयानवच्छिन्नाः सार्वभौमा महाव्रतम् जातिदेशकालसमयानवच्छिन्नाः सार्वभौमा महाव्रतम् शौचसन्तोषतपस्वाध्यायेश्वरप्रणिधानानि नियमाः शौचसन्तोषतपस्वाध्यायेश्वरप्रणिधानानि नियमाः शौचसन्तोषतपस्वाध्यायेश्वरप्रणिधानानि नियमाः वितर्कबाधने प्रतिपक्षभावनम् वितर्कबाधने प्रतिपक्षभावनम् वितर्कबाधने प्रतिपक्षभावनम् वितर्काहिंसादयः कृतकारितानुमोदिता लोभक्रोधमोहपूर्वका मृदुमध्याधिमात्रा दुःखाज्ञानानन्तफला इति प्रतिपक्षभावनम् वितर्काहिंसादयः कृतकारितानुमोदिता लोभक्रोधमोहपूर्वका मृदुमध्याधिमात्रा दुःखाज्ञानानन्तफला इति प्रतिपक्षभावनम् वितर्काहिंसादयः कृतकारितानुमोदिता लोभक्रोधमोहपूर्वका मृदुमध्याधिमात्रा दुःखाज्ञानानन्तफला इति प्रतिपक्षभावनम् अहिंसा प्रतिष्ठायान्तत्सन्निधौ वैरत्यागः अहिंसा प्रतिष्ठायान्तत्सन्निधौ वैरत्यागः अहिंसा प्रतिष्ठायान्तत्सन्निधौ वैरत्यागः सत्यप्रतिज्ञाविधिर्भूतेषु
सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम् ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः अपरिग्रहस्थैर्ये जन्मकथन्ता सम्बोधः अपरिग्रहस्थैर्ये जन्मकथन्ता सम्बोधः अपरिग्रहस्थैर्ये जन्मकथन्ता सम्बोधः शौचात् स्वाङ्गजुगुप्सा परैरसंसर्गः शौचात् स्वाङ्गजुगुप्सा परैरसंसर्गः शौचात् स्वाङ्गजुगुप्सा परैरसंसर्गः सत्त्वशुद्धिसौमनस्यैकाग्र्येन्द्रियजयात्मदर्शन योग्यत्वानि च सत्त्वशुद्धिसौमनस्यैकाग्र्येन्द्रियजयात्मदर्शन योग्यत्वानि च सत्त्वशुद्धिसौमनस्यैकाग्र्येन्द्रियजयात्मदर्शन योग्यत्वानि च सत्त्वशुद्धिसौमनस्यैकाग्र्येन्द्रियजयात्मदर्शन योग्यत्वानि च सन्तोषादनुत्तमसुखलाभः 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 कायेन्द्रियसिद्धिरशुद्धिक्षयात् तपसः कायेन्द्रियसिद्धिरशुद्धिक्षयात् तपसः कायेन्द्रियसिद्धिरशुद्धिक्षयात् तपसः स्वाध्यायादिष्टदेवता संप्रयोगः स्वाध्यायादिष्टदेवता संप्रयोगः स्वाध्यायादिष्टदेवता संप्रयोगः समाधिसिद्धिरीश्वरप्रणिधानात् समाधिसिद्धिरीश्वरप्रणिधानात् समाधिसिद्धिरीश्वरप्रणिधानात्
स्थिरसुखमासनम् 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 प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम् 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 ततो द्वन्द्वानभिघातः ततो द्वन्द्वानभिघातः ततो द्वन्द्वानभिघातः तस्मिन् सति श्वासप्रश्वासयोर्गतिविच्छेदः प्राणायामः तस्मिन् सति श्वासप्रश्वासयोर्गतिविच्छेदः प्राणायामः तस्मिन् सति श्वासप्रश्वासयोर्गतिविच्छेदः प्राणायामः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसंख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसंख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसंख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः ततः क्षीयते प्रकाशावरणम् ततः क्षीयते प्रकाशावरणम् ततः क्षीयते प्रकाशावरणम् धारणासु च योग्यता मनसः धारणासु च योग्यता मनसः धारणासु च योग्यता मनसः स्वविषया संप्रयोगे चित्तस्य स्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः स्वविषया संप्रयोगे चित्तस्य स्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः स्वविषया संप्रयोगे चित्तस्य स्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः ततः परमावश्यतेन्द्रियाणाम् ततः परमावश्यतेन्द्रियाणाम् ततः परमावश्यतेन्द्रियाणाम् इति श्रीपातञ्जलयोगदर्शने साधनपादो नाम द्वितीयः पादः। इति श्रीपातञ्जलयोगदर्शने
साधनपादो नाम द्वितीयः पादः। इति श्रीपातञ्जलयोगदर्शने साधनपादो नाम द्वितीयः पादः।